अथाष्टात्रिंशः सर्गः। ततः स कपिशार्दूलस्तेन वाक्येन तोषितः सीतामुवाच तच्छ्रुत्वा वाक्यम् वाक्यविशारदः युक्तरूपम् त्वया देवि भाषितम् शुभदर्शने सदृशम् स्त्रीस्वभावस्य साध्वीनाम् विनयस्य च स्त्रीत्वान्न त्वम् समर्थासि सागरम् व्यतिवर्तितुम् मामधिष्ठाय विस्तीर्णम् शतयोजनमायतम् द्वितीयम् कारणम् यच्च ब्रवीषि विनयान्विते रामादन्यस्य नार्हामि संसर्गमिति जानकी एतत्ते देवि सदृशम् पत्न्यास्तस्य महात्मनः काह्यन्या त्वामृते देवि ब्रूयाद्वचनमीदृशम् श्रोष्यते चैव काकुत्स्थः सर्वम् निरवशेषतः चेष्टितम् यत्त्वया देवि भाषितम् च ममाग्रतः कारणैर्बहुभिर्देवि रामप्रियचिकीर्षया स्नेहप्रस्कन्न मनसा मयैतत्समुदीरितम् लङ्काया दुष्प्रवेशत्वाद्दुस्तरत्वान्महोदधेः सामर्थ्यादात्मनश्चैव मयैतत्समुदीरितम् इच्छामि त्वाम् समानेतुमद्यैव रघुनन्दिना गुरुस्नेहेन भक्त्या च नान्यथा तदुदाहृतम् यदि नोत्सहते यातुम् मया सार्धमनिन्दिते अभिज्ञानम् प्रयच्छत्वम् जानीयाद्राघवो हि यत् एवमुक्ता हनुमता सीता सुरसुतोपमा उवाच वचनम् मन्दम् बाष्पप्रग्रथिताक्षरम् इदम् श्रेष्ठमभिज्ञानम् ब्रूयास्त्वम् तु मम प्रियम् शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पदे तापसाश्रमवासिन्याः प्राज्यमूलफलोदके तस्मिन् सिद्धाश्रिते देशे मन्दाकिन्यविदूरतः तस्योपवनखण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिले क्लिन्नो ममाङ्के समुपाविशः ततो माम् समायुक्तो वायसः पर्यतुण्डयत् तमहम् लोष्टमुद्यम्य वारयामि स्म वायसम् दारयन् स च माम् काकस्तत्रैव परिलीयते न चाप्युपारमन्मांसाद्भक्षार्थी बलिभोजनः उत्कर्षन्त्याम् च रशनाम् क्रुद्धायाम् मयि पक्षिणे स्रंसमाने च वसने ततो दृष्टा त्वया ह्यहम् त्वया विहसिता चाहम् क्रुद्धा संलज्जिता तदा भक्ष्यगृद्धेन काकेन दारिता त्वामुपागता ततः श्रान्ताहमुत्सङ्गमासीनस्य तवाविशम् क्रुध्यन्तीव प्रहृष्टेन त्वयाहम् परिसान्त्विता बाष्पपूर्णमुखी मन्दम् चक्षुषी परिमार्जती लक्षिताहम् त्वया नाथ वायसेन प्रकोपिता परिश्रमाच्च सुप्ता हे राघवाङ्केऽस्म्यहम् चिरम् पर्यायेण प्रसुप्तश्च ममाङ्के भरताग्रजः स तत्र पुनरेवाथ वायसः समुपागमत् ततः सुप्तः प्रबुद्धाम् माम् राघवाङ्कात् समुत्थिताम् वायसः सहसागम्य विददारस्तनान्तरे पुनः पुनरथोत्पत्य विददार समाम् भृशम् ततः समुत्थितो रामो मुक्तैः शोणितबिन्दुभिः समाम् दृष्ट्वा महाबाहुर्वितुन्नाम् स्तनयोस्तदा आशीविष इव क्रुद्धः श्वसन् वाक्यमभाषत केन तेनागनासोरुविक्षतम् वै स्तनान्तरम् कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना वीक्षमाणस्ततस्तम् वै वायसम् समवैक्षत नखैः सरुधिरैस्तीक्ष्णैर्मामेवाभिमुखम् स्थितम् पुत्रः किल सशक्रस्य वायसः पतताम्बरः धरान्तरम् गतः शीघ्रम् पवनस्य गतौ समः ततस्तस्मिन्महाबाहुः कोपसंवर्तिते क्षणः वायसे कृतवान् क्रूराम् मतिम् मतिमताम्बरः सदर्भसंस्तरात् गृह्य ब्रह्मणोऽस्त्रेण योजयेत् सदीप्त इव कालाग्निर्जज्ज्वालाभिमुखो द्विजम्
सतम् प्रदीप्तम् चिक्षेप दर्भम् तम् वायसम् प्रति ततस्तु वायसम् दर्भः सोऽम्बरेऽनुजगामः अनुसृष्टस्तदा काको जगाम विविधाम् गतिम् त्राणकाम इमम् लोकम् सर्वम् वै विचचारः स पित्रा च परित्यक्तः सर्वैश्च परमर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणम् गतः सतम् निपतितम् भूमौ शरण्यः शरणागतम् वधार्हमपि काकुत्स्थः कृपया पर्यपालयत् परिद्यूनम् विवर्णम् च पतमानम् तमब्रवीत् मोघमस्त्रम् न शक्यम् तु ब्राह्मम् कर्तुम् तदुच्यता ततस्तस्याक्षिकाकस्य हिनस्ति स्म स दक्षिणम् दत्त्वा तु दक्षिणम् नेत्रम् प्राणेभ्यः परिरक्षितः स रामाय नमस्कृत्वा राज्ञे दशरथाय च विसृष्टस्तेन वीरेण प्रतिपेदे स्वमालयम् मत्कृते काकमात्रेऽपि ब्रह्मास्त्रम् समुदीरितम् कस्माद्यो माहरत्वत्तः क्षमसेतम् महीपते स कुरुष्व महोत्साहाम् कृपाम् मयि नरऋषभा त्वया नाथवती नाथ ह्यनाथा इव दृश्यते आनृशंस्यम् परो धर्मस्त्वत्त एव मया श्रुतम् जानामि त्वाम् महावीर्यम् महोत्साहम् महाबलम् अपारवारमक्षोभ्यम् गाम्भीर्यात् सागरोपमम् भर्तारम् स समुद्रायाधरण्या वासवोपमम् एवमस्त्रविदाम् श्रेष्ठो बलवान् सत्त्ववानपि किमर्थमस्त्रम् रक्षस्सु न योजयसि राघवा न नागानापि गन्धर्वा न सुरा न मरुद्गणाः रामस्य समरे वेगम् शक्ताः प्रतिसमीहितुम् तस्य वीर्यवतः कच्चिद्यद्यस्ति मयि सम्भ्रमः किमर्थम् न शरैस्तीक्ष्णैः क्षयम् नयति राक्षसान् भ्रातुरादेशमादाय लक्ष्मणो वा परम् तपः कस्य हेतोर्न माम् वीरः परित्राति महाबलः यदि तौ पुरुषव्याघ्रौ वाय्विन्द्रसमतेजसौ सुराणामपि दुर्धर्षौ किमर्थम् मामुपेक्षतः ममैव दुष्कृतम् किञ्चिन्महदस्ति न संशयः समर्थावपि तौ यन्माम् नावेक्षेते परम् तपौ वैदेह्यावचनम् श्रुत्वा करुणम् साश्रुभाषितम् अथाब्रवीन्महातेजा हनूमान् हरियूथपः त्वच्छोकविमुखो रामो देवि सत्येन ते शपे रामे दुःखाभिपन्ने तु लक्ष्मणः परितप्यते कथञ्चिद्भवती दृष्टा न कालः परिशोचितुम् इमम् मुहूर्तम् दुःखानामन्तम् द्रक्ष्यसि शोभने तावुभौ पुरुषव्याघ्रौ राजपुत्रौ महाबलौ त्वद्दर्शनकृतोत्साहौ लोकान् भस्मीकरिष्यतः हत्वा च समरक्रूरम् रावणम् सह बान्धवम् राघवस्त्वाम् विशालाक्षि स्वाम् पुरीम् प्रतिनेष्यति ब्रूहि यद्राघवो वाच्यो लक्ष्मणश्च महाबलः सुग्रीवो वापि तेजस्वी हरयो वा समागताः इत्युक्तवति तस्मिंश्च सीता पुनरथाब्रवीत् कौसल्यालोकभर्तारम् सुषुवेयम् मनस्विनी तम् ममार्थे सुखम् पृच्छ शिरसा चाभिवादय स्रजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यम् च विशालायाम् पृथिव्यामपि दुर्लभम् पितरम् मातरम् चैव सम्मान्याभिप्रसाद्य च अनुप्रव्रजितो रामम् सुमित्रायेन सुप्रजाः आनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थम् भ्रातरम् पालयन् वने सिंहस्कन्धो महाबाहुर्मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्माम् समाचरत् ह्रियमाणाम् तदा वीरो न तु माम् वेद लक्ष्मणः वृद्धोपसेवी लक्ष्मीवाञ्छक्तो न बहुभाषिता राजपुत्रप्रियः श्रेष्ठः सदृशः श्वशुरस्य मे मत्तः प्रियतरो नित्यम् भ्राता रामस्य लक्ष्मणः नियुक्तो धुर्यस्याम् तु तामुद्वहति वीर्यवान्
यम् दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरत् सममार्थाय कुशलम् वक्तव्यो वचनान् मम मृदुर्नित्यम् शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरः श्रेष्ठदुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्वाहे प्रमाणम् हरियूथप राघवस्त्वत्समारम्भान् मयि यत्नपरो भवेत् इदम् ब्रूयाश्च मे नाथम् शूरम् रामम् पुनः पुनः जीवितम् धारयिष्यामि मासम् दशरथात्मजा ऊर्ध्वम् मासान्न जीवेयम् सत्येनाहम् ब्रवीमि ते रावणेनोपरुद्धाम् माम् निकृत्या पापकर्मणा त्रातुमर्हसि वीरत्वम् पातालादिव कौशिकीम् ततो वस्त्रगतम् मुक्त्वा दिव्यम् चूडामणिम् शुभम् प्रदेयो राघवायेति सीता हनुमते ददौ प्रतिगृह्य ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्या योजयामास नह्यस्य प्राभवद्भुजः मणिरत्नम् कपिवरः प्रतिगृह्याभिवाद्य च सीताम् प्रदक्षिणम् कृत्वा प्रणतः पार्श्वतस्थितः हर्षेण महता युक्तः सीता दर्शनजेन सह हृदयेन गतो रामम् लक्ष्मणम् च सलक्षणम् मणिवरमुपगृह्य तम् महार्हम् जनकनृपात्मजया धृतम् प्रभावात् गिरिवरपवनावधूतमुक्तः सुखितमनाः प्रतिसङ्क्रमम् प्रपेदे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 38 सर्गः।